स्वामी शरणम, श्री गुरु शरणम। श्री गणेशाय नमः। स्वामी ओम। अनंतं वासुकिं शेषं पद्मनाभं च कम्बलं शंखपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः संतानं प्राप्यते नूनं संतानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च य पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ओम नागराजाय नमः। प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। स्वामी ओम। अनंतं वासुकिं शेषं पद्मनाभं च कम्बलं शंखपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः संतानं प्राप्यते नूनं संतानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च य पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ओम नागराजाय नमः। प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। स्वामी ओम। अनंतं वासुकिं शेषं पद्मनाभं च कम्बलं शंखपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः संतानं प्राप्यते नूनं संतानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च य पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ओम नागराजाय नमः। प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। स्वामी ओम। अनंतं वासुकिं शेषं पद्मनाभं च कम्बलं शंखपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः संतानं प्राप्यते नूनं संतानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च य पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ओम नागराजाय नमः। प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। स्वामी ओम। अनंतं वासुकिं शेषं पद्मनाभं च कम्बलं शंखपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः संतानं प्राप्यते नूनं संतानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च य पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ओम नागराजाय नमः। प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। स्वामी ओम। अनंतं वासुकिं शेषं पद्मनाभं च कम्बलं शंखपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः संतानं प्राप्यते नूनं संतानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च य पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ओम नागराजाय नमः। प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं संपूर्णम्। श्री गणेशाय नमः। स्वामी ओम। अनंतं वासुकिं शेषं पद्मनाभं च कम्बलं शंखपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः संतानं प्राप्यते नूनं संतानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत् सर्पदर्शनकाले वा पूजाकाले च य पठेत् तस्य विषभयं नास्ति
सर्वत्र विजयी भवेत्। ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। स्वामी ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत्। सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। स्वामी ॐ अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काल्यं तथा एतानि नवनामानि नागणा च महात्मनां सायंकाले पठे नित्यं प्रातःकाले विशेषतः सन्तानं प्राप्यते नूनं सन्तानस्य च रक्षकः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत्। सर्पदर्शनकाले वा पूजाकाले च यः पठेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ॐ नागराजाय नमः प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रं सम्पूर्णम्। जय नघा दत्तात्रेय।